नमः हरिः ओं गुरुब्रह्मः गुरुविष्णुः गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीमान् गोत्रवस्य गोत्रभवाय चण्डेश्वर गोत्रवस्य यजमानावेश्य महिलाइलयनावेश्य गिरिजानावेश्य मनोजकुमारनावेश्य तेजस्विनीनावेश्य सह कुटुम्बः पानसकलाक्षमास्थैर्य धैर्य वीर्य विजय अभयाय विद्यारण्य वृत्तरंगेन व्यवसाय व्यापारिक उद्योगरण्य वृत्तरंगेन अत्यंत अनुकूलित फलद्रस्तो श्रीनिवासी शास्त्रलिंगे स्वामी संपूर्ण परसाद्रस्तो अदा विवाह वार्षिक संदर्भेन अवश्य पूजांच करिष्यमानः पुष्पाలు వేస్తున్నాం అక్కడ। ఓం శివాయ నమః ఓం మహేశ్వరాయ నమః ఓం శంభవే నమః ఓం వినాయక నమః ఓం విరూపాక్ష నమః ఓం కవర్ధన నమః ఓం నీలలోహిత నమః ఓం కట్టువాగ నమః ఓం వీర నమః ఓం వీరేంద్ర వీరాగ్రగణ్య నమః ఓం వేదాంతరహిత నమః శ్రీ మహా परमेश्वराय नमः इति नानाविध परिमलवत्र अवश्य पूजांच समर्पयामि। अदा परिमल धूपम ओम वनस्पति नानागंधसमुदः अग्रसर्वदेवानां धूपयं पदगृहीतां श्रीमहाश्री शास्त्रलिंगेश्वर स्वामिने नमः इति परिमल धूपमा ग्रापयामि घंटानादान् श्रावयामि साक्षात् दीपं सन्दर्शयामि। अदा भर्वस्वभावं तच्चतुर्वरेण्यं वर्गो देवस्य मेधयो यनामज्योतिः परमेश्वरदेवताब्ज नमो नमः। प्रातःकाले मध्याह्नकाले नारिकेलफलानि विदनाञ्च समर्पयामि। ओम प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वदमानाय स्वाहा मध्ये मध्ये उदकपानीयां समर्पयामि। अद मङ्गलनीराजनं कृत्वा वामगारेभ्यो दगारेभ्यो घोरगोतरेभ्यः सर्वेभ्यो सर्वद्रवेभ्यो नमस्तेऽस्तु रुद्रोपेभ्यः। ओम विश्वमङ्गलमाङ्गल्ये विश्वविद्या विरोधनिष्ठारि बीजारे विश्वकर्मण्नमोऽस्तुते श्रीमहाश्रीशास्त्रलिङ्गेश्वर स्वामिने नमः इति आनन्दकर्पूरदिव्यमङ्गलनीराजनां सन्दर्शयामि। पार्वतीपते हर हर महादेव शङ्कर हर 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 शिवार्पणमस्तु। ओम शतमानं भवति शतायुः पुरुषायुष्येवेन्द्रिये प्रतिष्ठते शतमनन्तं भोजनैश्वर्यं भवति शतमिदं दीर्घमायुः।